वेलकम टू ईपीजी पाठशाला प्रोजेक्ट। भवतां सर्वेषां कृते ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः। अहं राष्ट्रियसंस्कृतसंस्थानस्य वेदव्यासपरिसरे अतिथिप्राध्यापकरूपेण व्याकरणविभागे कार्यरतः अस्मि। अधुना अहम् आद्यन्तौ टकितौ मिदचोन्त्यात् परः स्थानेन्तरतमः इत्येतेषां त्रयाणां सूत्राणां विषये अस्मिन् पाठे भवद्भ्यः बोधयितुम् इच्छामि। अस्मात् पाठात् आदेशागमयोः स्वभावविषये स्पष्टता, आद्यन्तौ टकितौ मिदचोन्त्यात् परः एतयोः सूत्रयोः आगमस्य स्थाननिर्णायकयोः सूत्रयोः विषये स्पष्टता भविष्यति। तथा स्थानेन्तरतमः इति सूत्रेण आदेशस्य प्रवृत्तिनियामकस्य सूत्रस्य च ज्ञानं भविष्यति। तथा यत्र अनेकविधमान्तर्यं तत्र स्थानत आन्तर्यं बलीयः इति परिभाषाम् अधिकृत्य तत्र नानाविधानाम् आन्तर्याणां च विषये च अत्र पाठे अहं प्रतिपादयामि। पाठप्रवेशात् प्राक् पाठमधिकृत्य किञ्चित् परिचयम् आदौ ददामि। शास्त्रे अस्मिन् यद्यपि शब्दस्य नित्यत्वं सिद्धान्तितं, तथापि लघुना उपायेन बहूनां शब्दानां प्रतिपत्तये वर्णेषु उपचयापचय विकाराः प्रकल्पिताः शास्त्रकारैः। उपचयो नाम आधिक्यम्, अपचयो नाम लोपः, विकारो नाम परिवर्तनम्। वर्णे वर्णान्तरस्य योजनम् अत्र शास्त्रे आगमशब्देन संबोध्यते, यस्तु वर्णोपचये अंतर्भवति। श्रूयमानः वर्णः अश्रवणविषयो भवति, यस्तु लोपे अंतर्भवति। एकस्य वर्णस्य स्थाने वर्णान्तरम् आदिष्टं भवति, यदत्र शास्त्रे आदेशशब्देन संबोध्यते, यस्तु वर्णविकारे अंतर्भवति। एवंच अत्र पाठे एतान् आगमादेशान् अधिकृत्य अहं प्रतिपादयामि। ततः प्राक् आदेशागमयोः स्वभावम् अधिकृत्य च ज्ञातव्यम्। शत्रुवदादेशः, मित्रवदागमः इति द्वे उक्ती वर्तेते। इमे उक्ती आदेशागमानां स्वभावबोधके। अतः आदेशः यमुद्दिश्य विहितः तस्य वर्णस्य अथवा तस्य शब्दस्य स्थाने तं वर्णं वा शब्दं वा स्थानिनम् अपनीय प्रवर्तते। आगमस्तु न तथा। यमुद्दिश्य विहितः तत्समीपदेशे प्रवर्तते इति कारणात् आदेशागमयोः स्वभावबोधके ते उक्ति सर्वात्मना चरितार्थे। तत्र आगमः त्रिविधः: टित्, कित्, मित् इति। ट इत् यस्य सः टित्, क इत् यस्य सः कित्, म इत् यस्य सः मित्। यस्मिन् आगमे टकारस्य इत्संज्ञा भवति सः आगमः टिदिति व्यवह्रियते। यस्मिन् आगमे ककारस्य इत्संज्ञा भवति सः आगमः किदिति व्यवह्रियते। यस्मिन् आगमे मकारः इत्संज्ञको भवति सः आगमः मिदिति व्यवह्रियते। यदि एते आगमाः उद्देश्यस्य समीपदेशे प्रवर्तन्ते तर्हि पूर्वत्र वा परत्र वा इति संशये जाते तदपनोदनाय प्रवृत्ते इमे सूत्रे आद्यन्तौ टकितौ मिदचोन्त्यात् परः इति। टिदागमः उद्देश्यस्य पूर्वत्र प्रवर्तते, किदागमः उद्देश्यस्य परत्र प्रवर्तते इति आद्यन्तौ टकितौ इति सूत्रं बोधयति। मिदागमः उद्देश्यस्य अन्त्याद् अचः परत्र भवति इति मिदचोन्त्यात् परः इति सूत्रं बोधयति। आदेशाः यस्याः स्थानिनः स्थाने प्रवर्तन्ते तत्समाः स्थानिना अत्यन्त सदृशा भवन्ति इति बोधयति स्थानेन्तरतमः इति सूत्रम्। एवंच पाठे अस्मिन् आदेशागमयोः स्थाननिर्णयबोधकानि एतानि त्रीणि सूत्राणि अधिकृत्य
प्रस्तूयते मया। अत्र चर्च्यमाणाः विषयबिन्दवः प्रथमः अंशः आद्यन्तौ टकितौ। आद्यन्तौ टकितौ इति सूत्रस्य अर्थः आदौ, तदुत्तरं तिदागमस्य उदाहरणं, तदुत्तरं किदागमस्य उदाहरणमिति प्रथमे अंशे एते त्रयः अंशाः चर्च्यन्ते। ततः परं द्वितीयः अंशः भवति मिदचोन्त्यात् परः। तस्मिन् अंशे मिदचोन्त्यात् परः इति सूत्रस्य अर्थः, ततः परं मिदागमस्य उदाहरणं। तत्र अंशे उदाहरणद्वयं प्रस्तौमि। ततः परं मिदचोन्त्यात् परः इत्यत्रैव तृतीयः अंशः चर्चनीयः वर्तते। समुदायस्य अन्त्यावयवत्वं बोधितं तस्य मिदागमस्य, तस्य प्रयोजनं किम् इति अत्र चर्च्यते। ततः परं तत्रैव चतुर्थः अंशः कश्चन प्रस्तूयते। अवयवावयवद्वारा समुदायावयवत्वं कुतो न अङ्गीकृतम् अत्र सूत्रे इति कश्चन विचारः अत्र प्रस्तूयते। एते विषयाः मिदचोन्त्यात् परः इति सूत्रान्तर्गताः भवन्ति। ततः परं स्थानेन्तरतमः इति सूत्रमधिकृत्य प्रस्तौमि। तत्र आदौ स्थानेन्तरतमः इति सूत्रस्य अर्थः, द्वितीयः अंशः सूत्रारम्भप्रयोजनं, ततः परं तत्रैव यत्र अनेकविधमान्तर्यं तत्र स्थानन्त आन्तर्यं बलीयः इति परिभाषायाः आरम्भः विवरणं च प्रस्तूयते। ततः परं नानाविध आन्तर्यम् अधिकृत्य च प्रस्तौमि। तत्र नानाविधान्तर्येषु स्थानसाम्यस्य उदाहरणम्, अर्थसाम्यस्य उदाहरणं, प्रमाणसाम्यस्य उदाहरणं, गुणसाम्यस्य उदाहरणं, ततः परं प्रसिद्ध एतत् चतुर्विध साम्येतर साम्यस्य उदाहरणं च, एतान् विषयान् सर्वान् अत्र अहम् अस्मिन् पाठे प्रस्तौमि। इत ऊर्ध्वं पाठे वयं प्रविशामः। आदौ आद्यन्तौ टकितौ इति सूत्रमधिकृत्य प्रतिपादयामि। आद्यन्तौ टकितौ इति सूत्रस्य अर्थः कः? आद्यन्तौ टकितौ इति हि सूत्रम्। आदिश्च अन्तश्च आद्यन्तौ, तश्च कुच टकौ, टकौ यितौ ययोः तौ टकितौ इति द्वन्द्वसमासः क्रियते। तश्च कुच टकौ, टकौ यितौ ययोः त्वौ इति द्वन्द्वगर्भितबहुव्रीहिः अयम्। अत्र टकौ इत्यत्र यः द्वन्द्वसमासः कृतः तत्र तश्च कुच टकौ इत्यत्र कशब्दः हलन्तत्वेन उपस्थापितः। यदि तश्च कश्च टकौ इति अकारान्तत्वं तत्र ककारात् परत्र यदि अकाराः कश्चन उच्चारणार्थ स्वीक्रियेत तर्हि टकौ यितौ ययोः तौ इति विग्रहे कृते तादृश विग्रहे टकेतौ इति रूपं स्यात्, टकितौ इति रूपं न स्यात्। अतः सूत्रे टकितौ इति शब्दश्रवणात् तश्च कुच टकौ इति तत्र ककारात् परत्र अकारः उच्चारणार्थतया कश्चन अतिरिक्तः न कल्प्यते इत्यपि कश्चन विषयः अत्र सूक्ष्मः विषयः द्रष्टव्यः वर्तते। ततः परं द्वन्द्वान्ते श्रूयमाणः प्रत्येकम् अभिसम्बध्यते इति न्यायेन इत् इत्येतत् टकार ककाराभ्यां सह अन्वेति। तथा च टकितौ इत्यस्मात् शब्दात् टित्कितौ इत्यर्थः लब्धः। एवं च टिदागमः उद्देश्यस्य आद्यावयवः सन् प्रवर्तते। किदागमः उद्देश्यस्य अन्तावयवः सन् च प्रवर्तते इत्यर्थः अस्मात् आद्यन्तौ टकितौ इत्यस्मात् सूत्रात् लभ्यते। अस्य सूत्रस्य उदाहरणमुखेन विवरणम् अत्र क्रियते। आदौ टिदागमस्य उदाहरणं पश्यामः। ह्रस्वनद्यापो नुट् इति सूत्रम्। ह्रस्वान्तात् नद्यन्तात् आबन्ताच्च अंगात् परस्य आमः नुडागमं विदधाति इदं सूत्रम्। राम इत्यस्मात् प्रातिपदिकात् षष्ठी बहुवचने आम् प्रत्यये कृते राम आम् इति स्थिते ह्रस्वान्ताद् अंगात् आम् प्रत्ययः परत्र वर्तते इति कारणात् ह्रस्वनद्यापो नुट् इति सूत्रेण आम् प्रत्ययस्य नुडागमः प्रवर्तते। नुडागमे टकारस्य हलन्त्यमिति सूत्रेण इत्संज्ञा भवति। उकारस्य उपदेशे अजनुनासिकयित् इत्यनेन सूत्रेण इत्संज्ञा भवति। अत्र नकारमात्रम् अवशिष्यते। इदानीम् अत्र नुडागमे टकारस्य इत्संज्ञाया सत्वात् अयम् आगमः टित् भवति। अस्य टित्वात् अयम् आगमः उद्देश्यात् आम् प्रत्ययात् पूर्वत्र अर्थात् तस्य आद्यवयवत्वेन प्रवर्तते, अर्थात् पूर्वत्र प्रवर्तते।
एवं सति राम नाम इति नुडागमे कृते स्थितिर्भवति। तदुत्तरं नामीति सूत्रेण दीर्घे कृते अट्कुप्वाङ्नुं व्यवायेपिति सूत्रेण नस्य अणत्वे कृते रामाणाम् इति रूपं सिद्धम्। अत्रैव अपरमेकम् उदाहरणं पश्यामः। आमि सर्वनाम्नः सुट् इति सूत्रं वर्तते। अदन्तात् सर्वनाम्नः परत्र विद्यमानस्य आमः सुडागमं विददाति इदं सूत्रम्। यथा नुडागमः टित् तद्वत् सुडागमोऽपि टित्। तत्र टकारस्य हलन्तमिति सूत्रेण इत्संज्ञा, उकारस्य उपदेश अजनुनासिक इत्सूत्रेण इत्संज्ञा भवति, सकारमात्रम् अवशिष्यते। अयमप्यागमः टित्। सर्व इति सर्वनाम संज्ञकः शब्दः अदन्तः। ततः परत्र आम् प्रत्ययः परत्र वर्तते। सर्व आम् इति स्थिते अदन्तात् सर्वनाम्नः परत्र आम् वर्तते इति कारणात् आमि सर्वनाम्नः सुट् इति सूत्रेण आमः सुडागमो भवति। टित्वात् उद्देश्यस्य आम् प्रत्ययस्य आद्यवयवः सन् प्रवर्तते, अर्थात् आमः पूर्वत्र सुडागमः प्रवर्तते। तेन सर्व साम् इति जाते। तदुत्तरं सुडागमे कृते सर्व साम् इति स्थितिर्भवति। तदुत्तरं बहुवचने झल्येत् इति सूत्रेण सर्वशब्दे यो अकारः वकारोत्तरवर्ती तस्य एत्वे कृते सर्वेषां, ततः परम् इनको आदेश प्रत्ययोः इति सूत्रेण सकारस्य शकारादेशे कृते सर्वेषाम् इति रूपं सिद्धं भवति। एवं च यः आगमः टित् वर्तते सः उद्देश्यस्य आद्यवयवः सन्, अर्थात् उद्देश्यात् पूर्वत्र प्रवर्तते इति अनेन सूत्रेण बोध्यते। ततः परं किदागमस्य उदाहरणम् एकं पश्यामः। नोः कुक्टुक्षरि इति हि सूत्रम्। नकार नकारयोः क्रमशः कुक्टुकौ आगमौ स्तः शरिपरे इति अस्य सूत्रस्य अर्थः। नकारस्य कुगागमः नकारस्य टुगागमः भवति शरि। प्राङ् षष्ठः इत्यत्र शकारे शरिपरे नकारस्य कुगागमः प्रवर्तते। सुगन् षष्ठः इत्यत्र च शकारे शरिपरे नकारस्य टुगागमः च विहितः। कुगागमे टुगागमे च हलन्त्यमिति सूत्रेण ककारस्य इत्संज्ञा भवति। उभयत्रापि उकारस्य उपदेशे अजनुनासिक इत् इति सूत्रेण इत्संज्ञा भवति। कुगागमे ककारमात्रम् अवशिष्यते, टुगागमे टकारमात्रम् अवशिष्यते। तेन इमौ आगमौ कित् भवतः। कित्वात् उद्देश्यस्य नकारस्य तथा नकारस्य च अन्तावयवौ सन्तौ प्रवर्तेते इमौ आगमौ, अर्थात् इमौ आगमौ उद्देश्यात् नकारात् नकारात् परत्र प्रवर्तेते भवतः। एवं सति नकारात् नकारात् परत्र च अनयोः आगमयोः कृतयोः प्राङ् षष्ठः इति रूपं सिद्ध्यति, सुगण्ट् षष्ठः इति रूपं च सिद्ध्यति। एवं च आद्यन्तौ टकितौ इति सूत्रेण टित्किदागमयोः स्थाननिर्णयः क्रियते इति स्पष्टमेव। एतावता अस्य सूत्रस्य व्याख्या सञ्जाता। एतदुत्तरं मिदचोन्त्यात् परः इति सूत्रम् अधिकृत्य वक्तुमिच्छामि। मिदचोन्त्यात् परः इति सूत्रस्य अर्थः कः इत्यादौ पश्यामः। मिदचोन्त्यात् परः इति सूत्रम्। मित् अचः अन्त्यात् परः इति पदच्छेदः। मिदागमस्य स्थाननिर्णयार्थं सूत्रमिदम् आरब्धं पाणिनिना। अन्त्याद् अचः, अचः इति निर्धारणार्थे षष्ठी। अचां मध्ये यो अन्त्यः तस्मात् इत्यर्थः लभ्यते अचः अन्त्यात् इत्यस्मात् पदसमूहात्। एवं च यः मिदागमः सः अचां मध्ये यो अन्त्यः तस्मात् परत्र भवति इति ज्ञायते। आद्यन्तौ टकितौ इत्यस्मात् सूत्रात् समास प्रविष्टस्यापि अंतपदस्य एकदेशस्य अनुवृत्तिर्भवति तत्र स्वरितस्वरस्य प्रतिज्ञानात्। एवं च यः मिदागमः अन्त्याद् अचः परत्र तस्य समुदायस्यैव अन्तावयवः सन् प्रवर्तते इत्ययमर्थः लब्धः। तदेव उक्तं मिदागमः यमुद्दिश्य विहितः तदवयवः यः अच्, अचां मध्ये यो अन्तिमः अच् ततः परत्र भवति तस्य समुदायस्यैव अन्तावयवश्च भवति इति। समुदायस्यैव अन्तावयवो भवति इत्यर्थः आद्यन्तौ टकितौ इति सूत्रात् अन्तपदानुवर्तनेन लभ्यते। तदुक्तं भट्टोजिदीक्षितेन सिद्धान्तकौमुद्याम् अचां मध्ये यो अन्त्यः तस्मात् परः तस्यैव अन्तावयवः मित् स्याद् इति। उदाहरणमुखेन सूत्रार्थः अत्र प्रतिपाद्यते।
नपुंसकस्य झलचः इति सूत्रम्। झलन्तस्य अजन्तस्य च क्लीबस्य नुमागमस्य सर्वनामस्थाने परे इति अस्य सूत्रस्य वृत्तिर्भवति। यशस् इति नपुंसकलिङ्गात् प्रातिपदिकात् प्रथमा विभक्ति बहुवचने जस् प्रत्यये कृते अनुबन्धलोपे कृते यशस् अस् इति जाते जस् प्रत्ययस्य जश्शशोषिः इति सूत्रेण स्यादेशे कृते शकारस्य लशक्वतद्धिते इति सूत्रेण इत्संज्ञायां लोपे च कृते शि सर्वनामस्थानम् इति सूत्रेण सर्वनामस्थानसंज्ञायां यशस् शब्दस्य नपुंसकलिङ्गत्वात् झलन्तत्वात् च नपुंसकस्य झलचः इति सूत्रेण नुमागमः भवति। तर्हि यशस् इति शब्दमुद्दिश्य नुमागमः विहितः। यशस् शब्दे अन्त्यः अच् शकारोत्तरवर्ती अकारः, अतः ततः परत्र नुमागमः भवति। तत्समुदायस्य अन्तावयवश्च भवति अयं नुमागमः। तथा च यशंस् इति जाते सान्तमहतः संयोगस्य इति सूत्रेण सान्तसंयोगस्य उपदायाः दीर्घे च कृते यशांसि इति जाते नश्चापदान्तस्य झलि इति सूत्रेण नकारस्य अनुस्वारे कृते यशांसि इति रूपं सिद्ध्यति। अतः अपरमेकम् उदाहरणम् अत्र पश्यामः। एवमेव ज्ञान इति नपुंसकलिङ्गात् प्रातिपदिकात् प्रथमा विभक्ति बहुवचने जस् प्रत्यये कृते अनुबन्धलोपे च कृते ज्ञान अस् इति जाते जस् प्रत्ययस्य जश्शशोषिः इति सूत्रेण स्यादेशे अनुबन्धलोपे च कृते शि सर्वनामस्थानमिति सूत्रेण स्यादेशस्य सर्वनामस्थानसंज्ञायां ज्ञानशब्दस्य नपुंसकलिङ्गत्वात् अजन्तत्वाच्च नपुंसकस्य झलचः इति सूत्रेण नुमागमः प्रवर्तते। तर्हि ज्ञानशब्दमुद्दिश्य विहितः नुमागमः। ज्ञानशब्दे जो अन्त्यः अच् नकारोत्तरवर्ती अकारः ततः परत्र नुमागमः भवति। तत्समुदायस्यैव सः अन्तावयवश्च भवति। तथा च ज्ञानन् इति जाते नान्तस्य उपदाया दीर्घस्यात् असम्बुद्धौ सर्वनामस्थाने परे इत्यर्थकेन सर्वनामस्थाने च असम्बुद्धौ इति सूत्रेण नान्तस्य उपधायाः दीर्घे कृते ज्ञानानि इति रूपं सिद्धं भवति। एतावता द्वाभ्याम् उदाहरणाभ्यां मिदचोन्त्यात् परः इति सूत्रस्य विवरणं दत्तं, स्पष्टीकृतं च। इत ऊर्ध्वं क्रियमाणः नुमागमः समुदायस्य अन्तावयवत्वेन किमर्थं बोधितः इत्यमुं विषयमधिकृत्य अत्र प्रस्तौमि। अन्त्यादचः परत्र प्रवर्तमानः नुमागमः तत्समुदायस्यैव अन्तावयवो भवति इत्यर्थः उक्तः वर्तते। तादृशकथनस्य च अत्र प्रयोजनमस्ति। अर्थात् अन्त्यादचः परत्र प्रवर्तमानः नुमागमः न अभक्तः सन् अर्थात् न कस्यापि अवयवो भूत्वा पृथक् तिष्ठति, नापि परसमुदायस्य प्रत्ययस्य अवयवो भूत्वा वा तिष्ठति इति तत्समुदायस्य अन्तावयवश्च भवति इति कथनेन लभ्यते। तथा च अन्त्याद् अचः परत्र प्रवर्तमानस्य नुमागमस्य अभक्तत्वे वा परसमुदायस्य आद्यवयवत्वे वा ज्ञानानि इत्यादौ दीर्घो न स्यात्। यतः ज्ञानानि इत्यत्र सर्वनामस्थाने च संबुद्धौ इति सूत्रेण दीर्घो विधीयते। आदौ तस्य अर्थः ज्ञातव्यः। नान्तस्य उपदायाः दीर्घस्यात् असंबुद्धौ सर्वनामस्थाने परे इति तस्य सूत्रस्य अर्थः। ज्ञान जस् इत्यवस्थायां जसः शिभाव क्रियते, शिभावोत्तरम् अनुबन्धलोपे कृते ज्ञान इति जायते। तत्र शिभावस्य सर्वनामस्थानसंज्ञा कृता। सर्वनामस्थानसंज्ञकं प्रत्ययं निमित्तीकृत्य नपुंसकस्य जलचः इति सूत्रेण ज्ञानशब्दस्य अजन्तत्वात् क्लीबत्वात् नुमागमः क्रियते सर्वनामस्थानसंज्ञकं प्रत्ययं निमित्तीकृत्य। तर्हि अयं नुमागमः यदि नापि प्रकृतेः अवयवः सन् प्रकृतिं सम्बध्य वा अथवा प्रत्ययं सम्बध्य वा यदि न तिष्ठेत्, पृथगेव तिष्ठेत्, तर्हि ज्ञानशब्दस्य अकारान्तत्वमेव स्यात्। अर्थात् ज्ञान इति अत्र एकः समुदायः, नकारः पृथक् तिष्ठति, ततः परं प्रत्ययभागः च पृथक् तिष्ठति। तथा च अस्मिन् लक्ष्ये त्रयः भागाः आयान्ति। एकः भागः प्रकृतिभागः, अपरः भागः मिदागमः,
तृतीयः भागः प्रत्ययभागः। तर्हि नकारस्य पूर्वावयव सम्बन्धोऽपि नास्ति, परसमुदाय सम्बन्धोऽपि नास्ति इति कारणात् अंगस्य नकारान्तत्वाभावात् सर्वनामस्थाने च संबुद्धौ इति सूत्रेण दीर्घः भवितुं नार्हति। एवमेव प्रवृत्तस्य नुमागमस्य प्रत्ययावयवत्वं यदि उच्येत, परस्य आद्यवयवत्वं वा यदि वा उच्येत, तदानीमपि स एव दोषः, अंगस्य नान्तत्वं न स्यात्। अंगस्य नान्तत्वाभावे सर्वनामस्थाने च संबुद्धौ इति सूत्रेण दीर्घः भवितुं नार्हति। तथा सति ज्ञानानि त्रपूनि इत्यादि निरूपानि न सिद्ध्येयुः। एतदर्थं नुमागमः तत्समुदायस्यैव अन्तावयवो भवति इत्यङ्गीकारः आवश्यकः। अन्यथा ज्ञानानि त्रपूनि इत्यादीनां रूपाणाम् असिद्धिरेव। अमुम् आशयं मनसि निधायैव ग्रन्थकर्त्रा तत्समुदायस्यैव अन्तावयवश्च भवति इत्यर्थः प्रतिपादितः। अतः अयम् अर्थः अवश्यं वक्तव्य एव। आद्यन्तौ टगितौ इत्यस्माद् अन्तपदम् अनुवर्त्य तत्समुदायस्यैव अन्तावयवो भवति इत्ययम् अर्थः प्रतिपादनीय एव। एतदुत्तरम् अवयवावयवद्वारा समुदायावयवत्व अंगीकारे कश्चन दोषः वर्तते। तं विषयम् अधिकृत्य अत्र प्रस्तौमि। अत्र काचित् शङ्का उदेति। प्रवर्तमानस्य नुमागमस्य तत्समुदायस्यैव अन्तावयवत्वं किमर्थमुक्तम्? अन्तिमस्य अज्वर्णस्यैव अवयवत्वं किमर्थं नोक्तम्? अन्तिमस्य अज्वर्णस्यैव अवयवत्वे कथितेपि प्रवर्तमानस्य नुमागमस्य तत्समुदायान्त्यावयवत्वम् अक्षतमेव भवति। कथमिति चेत् अवयवावयवः समुदायावयवः इति कश्चन न्यायः वर्तते। अयं न्यायः दीधिवेवीटाम् इति सूत्रेण इडागमस्य गुणनिषेधकेन ज्ञाप्यते। कथम् इति पश्यामः। भविता इति रूपं, भूधातोः लुटि प्रथमपुरुष एकवचने भविता इति रूपं। तत्र भूधातोः लुट् लकारः, तत्र शपं बाधित्वा स्यतासी लृटोः इत्यनेन सूत्रेण तास् विकर्ण प्रत्ययो भवति। लुटः स्थाने तिप् प्रत्ययः, पिपस्थाने लुटः प्रथमस्य डारौ रसः इति सूत्रेण डा आदेशः। डा इत्यत्र डकारस्य इत्संज्ञा लोपः। ततः परं तास् प्रत्ययः बलाद्यार्धातुकः इति कारणात् आर्धातुकस्य इद्बलादेः इति सूत्रेण तास् प्रत्ययस्य इडागमः। तर्हि भू इतास् आ इति स्थिते सार्वधातुकार्धातुको इति सूत्रेण अंगस्य गुणे कृते भो इतास् आ इति जाते, अवादेशे भवितास् आ इति जाते, डित्व सामर्थ्यात् तास् इत्यत्र टिलोपे कृते भवित् आ भविता इति रूपम्। तर्हि अत्र आकारः प्रत्ययभागः, भवित् इति प्रकृतिभागः, अर्थात् भवित् इत्यस्य अंगसंज्ञा वर्तते, आ इत्यस्य प्रत्ययत्वं वर्तते। आ इति प्रत्यय निरूपित अंगसंज्ञा भवित् इत्यत्र। अत्र भवित् इत्यत्र इकारस्य इडागमस्य पुगन्तलघुपदस्य च इति गुणे प्राप्ते गुणवारणार्थं दीधिवेवीटाम् इति सूत्रे इड्ग्रहणम् उपात्तं वर्तते। तास् प्रत्ययावशेष तकारावयवस्य इडागमस्य तत्समुदायावयवत्व असंभवेन तस्य इडागमस्य उपदात्वस्यैव असंभवात् पुगन्तलघुपदस्य च इति सूत्रेण गुणे अप्राप्ते इडागमस्य गुणनिषेधार्थं दीधिवेवीटाम् इति सूत्रे इड्ग्रहणोपादानं व्यर्थं भाति। एवं च व्यर्थं सत् अवयवावयवः समुदायावयवः इति न्यायं ज्ञापयति। यद्यपि इड्ग्रहणे अनुवर्तमाने पुनः आर्धातुकस्येड्बलादेः इति सूत्रे पुनः इड्ग्रहणम् ईटः विकारान्तराभावं ज्ञापयति इत्युक्त्वा दीधिवेवीटाम् इति सूत्रे इड्ग्रहणं प्रत्याख्यातं, तथापि लोके अंगुलेः हस्तावयवद्वारा शरीरावयवत्वं यथा क्लिप्तं तथा अत्रापि अवयवावयवस्य समुदायावयवत्वं सुलभमेव। एवं सति लोकदृष्टान्तमादाय अवयवावयवः समुदायावयवः इति न्यायस्य सुस्थिरत्वमेव। एवं च अवयवावयवः समुदायावयवः इति न्यायेन अन्तिमस्य अज्वर्णस्यैव अवयवत्वे बोधितेपि
प्रवर्तमानस्य नुमागमस्य तत्समुदायान्त्यावयवत्वम् अक्षतमेव भवति। अतः किमर्थं समुदायावयवत्वम् उक्तम्, किमर्थम् अन्तिम अज्वर्णावयवत्वं नोक्तम् इति चेत् उच्यते अन्तिमस्य अज्वर्णस्यैव अवयवत्वे बोधितेपि प्रवर्तमानस्य नुमागमस्य अवयवावयवः समुदायावयवः इति न्यायमादाय ज्ञानानि इत्यादौ दीर्घस्य सुलभत्वेपि समासे दोषः प्रसज्यते। पंच अरत्नयः प्रमाणम् येषां कुलानां तानि कुलानि पंचारत्नीनि इत्यत्र दोषः वर्तते। पंचारत्नीनि इत्यत्र तद्दितार्थोत्तरपद समाहारे च इति सूत्रेण तद्दितार्थे विषये संख्यावाचकस्य पंचन शब्दस्य अरत्नि शब्देन समासो भवति। प्रमाणार्थे अत्र मात्रच प्रत्यय कृतः वर्तते, तस्य च प्रमाणार्थक प्रत्ययस्य मात्रचः लुक् च भवति। पंच अरत्नयः प्रमाणम् येषां कुलानां तानि कुलानि पंचारत्नीनि कुलानि इति द्विगुसमासे पूर्वपद प्रकृतिस्वरः न स्यात्, स एव अत्र दोषः। अत्र पंचारत्नि शब्दस्य वृत्तौ नपुंसकत्वे सिद्धे तत्रापि बहुवचने नुमागमोत्तरं पदस्य विबध्यान्वाख्यान पक्षे अवयवावयवः समुदायावयवः इति न्यायाश्रयने उत्तरपदस्यापि नान्तत्वापत्या इगन्तत्व अपगमात् द्विगुसमासे इगन्तोत्तरपदे परे संख्यावाची पूर्वपदं प्रकृत्या स्यात् इत्यर्थकेन इगन्तकाल इत्यादि सूत्रेण पूर्वपद प्रकृतिस्वरो न स्यात्। नुमागमस्य तत्समुदायं प्रति अन्तावयवत्व कथने तु पंचारत्नि शब्दस्य नान्तत्वे सिद्धेपि उत्तरपदस्य इगन्तत्व अक्षयात् पूर्वपद प्रकृतिस्वरः सिद्ध्यत्येव। अतः एतत् फलमुद्दिश्यैव अन्तिमस्य अज्वर्णस्य अवयवत्वम् अनुक्त्वा प्रवर्तमानस्य नुमागमस्य तत्समुदायस्य अन्तावयवत्वमेव उक्तम्। तेन पंचारत्नि समुदायस्य अयं नुमागमः अन्तावयवो भवति, न तु उत्तरपदं यद् अरत्निपदं तस्य अन्तावयवो नास्ति। अतः उत्तरपदस्य नान्तत्वं नास्ति, अपि तु इगन्तत्वमेव, इगन्तत्वं तस्य अक्षतमेव। अतः इगन्ते उत्तरपदे परे पूर्वपद प्रकृतिस्वरश्च संख्यावाचकस्य सिद्ध्यति इति फलं वर्तते। एतावता मिदचोन्त्यात् परः इति सूत्रस्य व्याख्या कृता। तदुत्तरं स्थानेन्तरतमः इति सूत्रम् अधिकृत्य वयं पश्यामः। स्थानेन्तरतमः इति सूत्रस्य अर्थः। स्थाने अन्तरतमः इति हि सूत्रम्। स्थाने अन्तरतमः इति पदविभागः अत्र द्रष्टव्यः। अतिशयेन अन्तरः सदृशः अन्तरतमः। स्थानं नाम प्रसङ्गः। प्रसङ्गो नाम एकस्य वर्णस्य स्थाने वर्णान्तर प्रसक्तिरेव। स्थाने सति अर्थात् प्रसङ्गे सति अन्तरतमः आदेशः कर्तव्यः इति सूत्रार्थः सिद्ध्यति। इदं सूत्रं किमर्थम् आरब्धम् इति विचारम् अत्र कुर्मः। वर्णस्य स्थानिनः स्थाने यदा अनेके आदेशाः प्रवर्तन्ते युगपत्, तस्य स्थानिनः स्थाने अनेकेषां वर्णानाम् आदेशनस्य असम्भवात् पर्यायापत्या अनियमे प्राप्ते तदा स्थानिनः स्थाने एकस्य आदेशस्य नियमनाय सूत्रमिदम् आरब्धम्। एकस्य वर्णस्य स्थानिनः स्थाने यदा अनेके आदेशाः प्रवर्तन्ते तदा तस्य स्थानिनः स्थाने तेन स्थानिना सदृशतमः आदेश एव कर्तव्यः इति बोध्यते अनेन सूत्रेण। तेन यः आदेशः स्थानिना सदृशो नास्ति सः तस्य स्थाने न प्रवर्तते। उदाहरणमुखेन अयं विषयः प्रतिपाद्यते अत्र। इको यनचि इति हि सूत्रं सुप्रसिद्धं सूत्रम्। एकः स्थाने यनादेशो विधीयते अज्वर्णे परे अनेन सूत्रेण। सुधी उपास्यः इत्यस्मिन् लक्ष्ये ईकारः इग्वर्णः, तस्य स्थाने यनादेशः विधीयते। एकस्य इकः ईकारस्य स्थानिनः अनेके आदेशाः यन् प्रत्याहार घटकाः यावारा ल एते वर्णाः प्रवृत्ताः। ईकारेण स्थानिना सदृशतमः आदेशः तस्य स्थाने कर्तव्यः स्थानेन्तरतमः इति सूत्रानुसारम्। एवं च ईकारेण स्थानिना सदृशतमः आदेशः यकार एव। ईकारः तालव्यः, यकारोऽपि तालव्यः। अतः ईकारस्य स्थाने यकारः प्रवर्तते।
वकारस्तु दन्तोष्ट्यः, रेफः मूर्धन्यः, लकारः दन्त्यः। एवंच ईकारेण सदृशतमः आदेशः यकारः इति कारणात् सुधीयुपास्यः इत्यत्र ईकारस्य स्थाने यकारः प्रवर्तते, न तु अन्ये वर्णाः वाराल एते वर्णाः। तथा च सुध्युपास्यः इति अभीष्टं रूपं सिद्ध्यति। तथा च ईकारेण सह यावाराल इत्येतेषां वर्णानां सादृश्याभावात् यकारेतर वर्णाः निवृत्ता भवन्ति। एवमेव ऊरुल इत्येतेषां वर्णानां स्थाने च तत्तत् सदृशतमाः आदेशाः वाराल इत्येते एव प्रवर्तन्ते। अतः इदं सूत्रम् आरब्धं वर्तते एकस्य स्थानिनः स्थाने सदृशतम आदेश विधानाय प्रवर्तनाय। एतदुत्तरं यत्र अनेकविधमान्तर्यं तत्र स्थानत आन्तर्यं बलीयः इति परिभाषाम् अधिकृत्य अत्र प्रस्तौमि। स्थानेन्तरतमः इति सूत्रं किं कथयति? यदा एकस्य स्थानिनः स्थाने अनेके आदेशाः प्रवर्तन्ते तदानीं स्थानिना सदृशतमः आदेशः कर्तव्यः इति। एवमुक्तेपि क्वचित् दोषः प्रवर्तते। कथं? केन रूपेण? यत्र एकस्य स्थानिनः स्थाने सादृश्यमादाय पुनः बहवः आदेशाः प्रवर्तन्ते तत्रापि युगपत् तस्य स्थानिनः स्थाने अनेकेषां वर्णानाम् आदेशनस्य असंभवात् पर्यायापत्या अनियमे प्राप्ते तदा तस्य स्थानिनः स्थाने स्थानिना सह यस्य आदेशस्य स्थानसाम्यमस्ति स एव आदेशः यथा स्यात् इति नियमनाय परिभाषेयम् आरब्धा वर्तते, यत्र अनेकविधमान्तर्यं तत्र स्थानत आन्तर्यं बलीयः इति। उदाहरणमुखेन पुनः इमां परिभाषाम् अत्र स्पष्टीकुर्मः। जिजये इत्यस्मात् धातोः परत्र एरच् इति सूत्रेण अच् प्रत्यये कृते जि अ इति जाते सार्वधातुक आर्धधातुकयोः इति सूत्रेण गुणः प्रवर्तते। अत्र गुणः इति संज्ञा आकार इकार उकाराणां विद्यते। जि अ इत्यवस्थायाम् इकारस्य स्थाने सदृशतमः आदेशः कर्तव्यः इति स्थानेन्तरतमः इति सूत्रेण उक्तत्वात् सादृश्यात् अकारोपि प्राप्तः एकारोपि प्राप्तः। इकारेण अकारस्य मात्रा साम्यमस्ति। इकारः एकमात्रिकः, अकारोप्येकमात्रिकः, अतः इकारेण अकारस्य मात्रा साम्यमस्ति। इकारेण एकारस्यापि स्थान साम्यं वर्तते। इकारः तालव्यः, एकारोपि कण्ठतालव्यः, अतः इकारेण एकारस्य स्थानसाम्यम् अस्ति। अतः इकारस्य स्थाने अकारोपि प्राप्तः एकारोपि प्राप्तः। तर्हि कः आदेशः इकारस्य स्थाने कर्तव्यः? यतः अत्र पुनः साम्यमादाय सादृश्यमादाय द्वौ आदेशौ प्रवर्तेते अत्र इकारस्य स्थाने। तथा च परिभाषा इयं किं बोधयति? यत्र नानासाम्यं पुरस्कृत्य एकस्य स्थानिनः स्थाने बहवः आदेशाः प्राप्नुवन्ति तदा यस्य आदेशस्य स्थानिना सह स्थानसाम्यमस्ति सः आदेशः तस्य स्थानिनः स्थाने कर्तव्य इति। प्रकृते तु इकारेण स्थानसाम्यम् एकारस्यैव वर्तते, न तु अकारस्य इत्यतः जि अ इत्यस्मिन् लक्ष्ये इकारस्य स्थाने एकारादेशे जे अ इति जाते अयादेशे च कृते जयः इति रूपं सिद्ध्यति। एवंच नानाविधसाम्यम् आदाय अनेकादेश प्रसक्तिस्थले अतिप्रसक्तिवारणाय परिभाषेयम् आरब्धा इति स्पष्टं जातम्। ततः परं पूर्वोक्त परिभाषारम्भात् वयं ज्ञातुं शक्नुमः बहुविधसाम्यानि वर्तन्ते इति। अतएव परिभाषा सा सार्थकी भवति। एकविधमेव साम्यं तर्हि अस्याः परिभाषायाः आरम्भने न किञ्चित् प्रयोजनं स्यात्। अतः एतत् परिभाषायाः सत्वादेव वयं ज्ञातुं शक्नुमः बहुविधसाम्यानि वर्तन्ते इति। तर्हि कानि च तानि साम्यानि इति प्रश्नः मनसि उदेति। तस्य समाधानम् उच्यते। मुख्यतः साम्यं चतुर्विधं: स्थानसाम्यं, अर्थसाम्यं, प्रमाणसाम्यं, गुणसाम्यम् इति। स्थानसाम्यस्य उदाहरणं तु उक्तम् इको एनचि इति सूत्रमेव, तदधिकृत्य पूर्वमेव प्रतिपादितम्। इत ऊर्ध्वम् अर्थसाम्यम् अधिकृत्य प्रतिपादयामि। अथ अर्थसाम्यस्य उदाहरणम्। अर्थसाम्यस्य उदाहरणं तु तृज्वत् क्रोष्टुः इति सूत्रम्। क्रोष्टु इति उकारान्तोऽयं शब्दः
तृजन्तवद् भवति सर्वनामस्थाने परे इति तदर्थः। तृजन्ताः शब्दास्तु बहवः सन्ति। भोक्तृ, गन्तृ, मातृ, दातृ, क्रोष्टृ इत्येवमादयः। एवं च क्रोष्टु इति उकारान्तस्य शब्दस्य स्थाने कः तृजन्तः आदेशत्वेन भवति इति संशये जाते क्रोष्टु शब्दः शृगालवाचकः। क्रोष्टृ शब्दः तृजन्तोऽपि शृगालवाचकः। कृषु धातोः उभयत्र तुल्यत्वात् अर्थसाम्यं वर्तते क्रोष्टु शब्द क्रोष्टृ शब्दयोः। अतः क्रोष्टु इति उकारान्तेन शब्देन सह क्रोष्टृ इति तृजन्त शब्दस्य अर्थसाम्यमस्ति, न तु इतरैः तृजन्तैः शब्दैः इति कृत्वा इतरे ये तृजन्ताः शब्दाः भोक्तृ, गन्तृ, मातृ, दातृ प्रभृतयः ते निवृत्ता भवन्ति। क्रोष्टु शब्दस्य उकारान्तस्य स्थाने क्रोष्टृ शब्दः तृजन्त एव आदेशत्वेन प्रवर्तते अर्थसाम्यमादाय। इदम् अर्थसाम्यस्य उदाहरणं भवति। एतदुत्तरं प्रमाणसाम्यस्य उदाहरणं। प्रमाणं नाम किं? प्रमाणं नाम मात्रा, वर्णोच्चारण काल परिमाण विशेषः इत्यर्थः। मात्रासाम्यस्य उदाहरणं भवति अदसोसेर् दादु दोमः इति सूत्रमेव। अदशब्दावयवस्य दकारस्य मकारादेशः दकारात् परत्र विद्यमानस्य उकारादेशश्च विधीयते अनेन सूत्रेण। उ इत्युच्यमाने अणुदित् सूत्रबलेन तस्य अण्प्रत्याहार प्रविष्टत्वात् अष्टादशानाम् उकाराणाम् अत्र उपस्थितिः भवति। यद्यपि अभिधीयमान एव अन् स्वसवर्णान् गृह्णाति उकारस्तु विधीयमानः, तथापि न अष्टादश उकारान् न गृह्णाति इति वक्तव्यं। तथापि भाव्यमानोऽप्युकारः सवर्णान् गृह्णाति इति परिभाषया तेन विधीयमानेन उकारेण स्वसवर्णानाम् अष्टादशानाम् उकाराणां ग्रहणं भवत्येव। एवं च अदशब्दात् औप्रत्यये त्यदादीनामः इति सूत्रेण अत्वे अतोगुणे इति सूत्रेण पररूपे वृद्धौ च कृतायाम् अदौ इति जाते अत्र दकारस्य मकारादेशः औकारस्य स्थाने उकारादेशश्च प्रवृत्तः। दकारस्य स्थाने मकारादेशे कृते औकारस्य उकारादेशः कर्तव्यः इत्युक्तम्। तर्हि औकारः द्विमात्रिकः। अष्टादशानाम् उकाराणाम् उशब्देन अत्र उपस्थितिः भवति। एकस्य औकारस्य स्थाने अष्टादशानामपि उकाराणां प्रवृत्तिः दुर्वाच्या। अतः कः तत्र औकारस्य स्थाने प्रवर्तते इति संशये जाते औकारः द्विमात्रिकः दीर्घः, तेन सह मात्रासाम्यं दीर्घस्य ऊकारस्यैव अस्ति इति कारणात् औकारस्य स्थाने ऊकारादेशः दीर्घः प्रवर्तते। तथा सति अमु इति इष्टरूपं सिद्ध्यति। इदं भवति प्रमाणसाम्यस्य उदाहरणम्। इतः परं गुणसाम्यस्य उदाहरणं पश्यामः। गुणो नाम बाह्यप्रयत्नः। तदुदाहरणं तावत् झयोः अन्यतरस्याम् इति सूत्रमेव। झयः परस्य हस्य पूर्वसवर्णः विधीयते अनेन सूत्रेण। वाग् हरिः इत्यस्मिन् लक्ष्ये अस्य सूत्रस्य प्रवृत्तिर्भवति। हकारः झैवर्णः, वाग् हरिः इत्यस्मिन् लक्ष्ये झयोः अन्यतरस्याम् इति सूत्रस्य प्रवृत्तिर्भवति। अत्र हकारः झैवर्णात् गकारात् परत्र वर्तते। तस्य हकारस्य स्थाने गकारसवर्णः आदेशः कर्तव्यः। गकारसवर्णास्तु ख, ख, ग, घ, ङ इत्येते वर्णाः भवन्ति। एतेषु पञ्चसु वर्णेषु कः हकारस्य स्थाने कर्तव्यः इति संशये जाते बाह्यप्रयत्नसाम्यमादाय आदेशः अत्र क्रियते। हकारः संवारनादघोषमहाप्राणप्रयत्नवान्। एते संवारनादघोषमहाप्राणाः एव गकारस्य बाह्यप्रयत्नाः इत्यतः हकारस्य स्थाने घकार एव भवति। हकारस्तु संवारनादघोषमहाप्राणप्रयत्नवान्। तस्य स्थाने एतेषु ख, क, ख, ग, घ, ङ एतेषु वर्णेषु संवारनादघोषमहाप्राणः या एव घकारस्यापि बाह्यप्रयत्नः इत्यतः हकारस्य स्थाने घकार एव आदेशत्वेन भवति। अन्ये क, ख, ग, ङ एते वर्णाः निवर्तन्ते। ककार, गकार, ङकाराणाम् एतेषां वर्णानाम् अल्पप्राणप्रयत्नवत्वात्
ते न प्रवर्तन्ते हकारस्य स्थाने। खकारः यद्यपि महाप्राण प्रयत्नवान् तथापि विवार श्वास अघोष प्रयत्नवत्वात् सोपि हकारस्य स्थाने न प्रवर्तते निवर्तते एव। एवं च हकारस्य यः बाह्य प्रयत्नः वर्तते संवारः नादः घोषः महाप्राणश्च स एव बाह्य प्रयत्नः घकारस्यापि इति कारणात् हकारस्य स्थाने घकारादेशो भवति। तेन वाग्घरिः इति इष्टं रूपं सिद्ध्यति। ततः परं मुख्यतः इमानि चत्वारि प्रसिद्धानि साम्यानि प्रतिपादितानि। एतदुत्तरम् एतेभ्यः साम्येभ्यः अतिरिक्तं किञ्चित् साम्यम् अत्र प्रतिपाद्यते। इमानि चत्वारि साम्यानि अतिरिच्यापि साम्यानि वर्तन्ते। द्वयोः वर्णयोः साम्यराहित्यमपि एकं साम्यम् इत्यभिप्रायेण अनान्तर्यमेव तयोरान्तर्यम् इत्युक्तं वर्तते स्थानेन्तरतम इति सूत्रे भाष्ये। अतएव ऋकारस्य स्थाने गुणे कर्तव्ये अयेवो एतेषु कः कर्तव्यः इति संशये जाते इकारोकारयोः एकार उकारयोः परस्परं स्थानसाम्येन स्थान्यादेशभाव संबंधस्य संभवात् सुस्थिरत्वात् ऋकारस्य सदृश आदेशाभावात् अकारस्य सदृश स्थानित्वाभावात् नष्टाश्वदग्धरत न्यायेन ऋकारस्य अकारादेश क्रियते। कोऽयं नष्टाश्वदग्धरत न्यायः? द्वौ पुरुषौ वर्तेते, उभयोः सविदे अश्वरथौ वर्तेते। एकस्य अश्वः नष्टः अपरस्य रथः दग्धः। तर्हि यथा परस्परं विनिमयेन उभौ अपि तत्र रथाश्वयोः योजनेन कार्यं यदा साधयतः ताभ्याम् अश्वरथाभ्यां तद्वदेव अत्र ऋकारस्य सदृशः आदेशः नास्ति, अकारस्य सदृशः स्थानी नास्ति। एतादृशयोः ऋकारकारयोः परस्परं विनिमयेन ऋकारस्य स्थाने अकारः आदेशत्वेन प्रवर्तते गुणसम्यकः। तदपि उरन् रपरः इति सूत्रानुसारं रपरस्सन् प्रवर्तते। एवं च आनन्तर्यमेव तयोः ऋकारकारयोर् आन्तर्यम् इति स्थानेन्तरतम भाष्ये उक्तम्। एतदेव भवति साम्यराहित्यमप्येकं साम्यम् इति। ततः परं पादशब्दस्य पदादेशो विधीयते पद्दन्नो मा सृन् निशसन् यूषन् दोषन् यकैं छकन् नुदन् आसैं छस् प्रभृतिषु इति सूत्रेण पादशब्दस्य पदादेशो विधीयते। अत्र वर्णानुपूर्वी साम्यमपि एकं साम्यं स्वीक्रियते। अतएव पादशब्दस्य पदादेशः कृतः। चरणशब्दस्य वा उत अंग्रिशब्दस्य वा पदादेशो नास्ति। एवं च पादशब्दस्य स्थाने पद्दन्नो मा इत्यादि सूत्रेण पदादेशः भवति। तत्र पादपद शब्दयोः वर्णानुपूर्वी साम्यस्य सत्वात् पादशब्दस्य स्थाने पदादेशः प्रवर्तते, न तु चरणांग्री शब्दानां स्थाने। चरणादि शब्दानां विषये भिन्न आनुपूर्विकत्वात् चरणादि भिन्न आनुपूर्विकानां शब्दानां स्थाने पदादेशो नास्ति। एवं च प्रसिद्ध इतरा साम्यान् अधिकृत्यापि अत्र साम्यद्वयं किञ्चित् अतिरिक्तं प्रतीयते इति शम्।